केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। सिद्धांत कौमुद्यां कारक प्रकरणं येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। सम्प्रति अत्र पाठे कारक प्रकरणाय भवते स्वागतम्। अस्मिन् प्रथम पाठे प्रथमा विभक्तिः इति विषये चर्चा पाठः चलति। प्रथम पाठे प्रस्तावना उद्देश्यम् इति वर्तते, तदनन्तरं ग्रन्थपाठः वर्तते। अस्मिन् पाठे प्रातिपदिकार्थलिङ्गप्रमाणवचनमात्रे प्रथमा इति सूत्रव्याख्यानं क्रियते, एवं संबोधने च इति सूत्रव्याख्यानमपि क्रियते। प्रस्तावनायां भवता एतदवगन्तव्यमस्ति, नव्यव्याकरण आचार्यसेतु पाठ्यक्रमे निर्धारितस्य कारकप्रकरणसिद्धान्तकौमुदीतः ग्रन्थस्य कारकप्रकरणे भवतां स्वागतम् इति आदौ स्वागतं व्याहृतम्। व्याकरणशास्त्रे कारकप्रकरणस्य अत्यधिकं महत्त्वं वर्तते। व्याकरणशास्त्रम् अधीतम् इत्युक्ते कारकप्रकरणं सम्यक् ज्ञातम् इत्यर्थः। तादृशकारकप्रकरणम् इदानीं भवद्भ्यः मया पाठनीयं वर्तते। अत्र पाठे पूर्वोक्तरीत्या प्रातिपदिकार्थलिङ्गप्रमाणवचनमात्रे प्रथमा एवं संबोधने च इति द्वयोः सूत्रयोः व्याख्यानम् उदाहरणे सूत्रार्थस्य समन्वयः इत्यादिकं क्रियते। अत्र सूत्रे बहवः पङ्क्तयः सन्ति। तासां पङ्क्तीनाम् अर्थः कः इति स्पष्टतया ज्ञानं भवतः भविष्यति। अस्य पाठस्य उद्देश्यम्, अस्य पाठस्य अध्ययनेन भवान् प्रातिपदिकार्थलिङ्गप्रमाणवचनमात्रे प्रथमा इति सूत्रस्य विग्रहम् अर्थञ्च ज्ञातुं, लेखितुं, बोधयितुं च समर्थः भविष्यति। अत्र सूत्रे समागतानां कौमुदीस्थपङ्क्तीनां व्याख्यानेपि क्षमः भविष्यति। संबोधने च इति सूत्रस्य अर्थं ज्ञातुं वर्णयितुं च भवान् समर्थः भविष्यति। ग्रन्थपाठः इत्थं वर्तते। प्रातिपदिकार्थलिङ्गप्रमाणवचनमात्रे प्रथमा नियतोपस्थितिकः प्रातिपदिकार्थः मात्रशब्दस्य प्रत्येकं योगः प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये संख्यामात्रे च प्रथमा स्यात्। उच्चैः नीचैः कृष्णः श्रीः ज्ञानम्। अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणम्। अनियतलिङ्गास्तु लिङ्गमात्राद्याधिक्यस्य तटः तटी तटं परिमाणमात्रे द्रोणो व्रीहिः द्रोणरूपं यत्परिमाणं तत्परिच्छिन्नो व्रीहिः इत्यर्थः। प्रत्ययार्थे परिमाणे प्रकृत्यर्थः अभेदेन संसर्गेण विशेषणं। प्रत्ययार्थस्तु परिच्छेद्य परिच्छेदकभावेन व्रीहौ विशेषणम् इति विवेकः। वचनं संख्या एकः द्वौ बहवः इह उक्तार्थत्वाद् विभक्तेः अप्राप्तौ वचनम्। प्रातिपदिकार्थलिङ्गप्रमाणवचनमात्रे प्रथमा इति सूत्रं द्विपदं सूत्रम्। एकं सूत्रं भवान् अवलोकयति चेत् तत्र इमे अंशाः भवता वक्तव्याः। पदच्छेदो पदार्थोक्तिः विग्रहो वाक्ययोजना पूर्वपक्षोऽर्थसिद्धान्तः षड्विधं व्याख्यानलक्षणम् इति। सूत्रदर्शनेन आदौ पदच्छेदः कर्तव्यः, तदनन्तरं तत्पदं
कस्यां विभक्तौ वर्तते इति वक्तव्यम्। यदि तस्मिन् पदे समासः वर्तते तर्हि कः समासः इति विग्रहवाक्यं प्रदर्शनीयम्। सूत्रेषु अदृष्टं पदं पूर्वसूत्रात् अनुवर्तते इति भवान् पूर्वस्यां कक्षायाम् अधीतवान्। कस्मात् सूत्रात् किं पदम् अनुवर्तते इति वक्तव्यम्। तदनन्तरं सूत्रे पूर्वपक्षः अस्ति चेत् पूर्वपक्षः कर्तव्यः। तदनन्तरं पूर्वपक्ष अपसरणपूर्वकं सिद्धान्तः उपस्थापनीयः। एतत् व्याख्यानस्य लक्षणं भवति। तथैव वयमिदानीं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रविषये पश्यामः। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति पदच्छेदः। द्विपदम् इदं सूत्रं। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति सप्तमी विभक्ति एकवचनं। प्रथमा इति प्रथमा विभक्ति एकवचनम्। इदं सूत्रं प्रथमा विभक्तिविधायकं सूत्रं भवति। षड्विधसूत्रेषु इदं विधिसूत्रं भवति। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशो अधिकारश्च षड्विधं सूत्रलक्षणम् इति पूर्वस्मिन् पाठे भवता सम्यक् अधीतं वर्तते। एवञ्च प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति पदच्छेदः द्विपदं सूत्रं। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति सप्तमी विभक्ति एकवचनं। प्रथमा इति प्रथमा विभक्ति एकवचनं विधीयमानं पदम्। विग्रहः अत्र वर्तते प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इत्यत्र। अतः विग्रहवाक्यमिदानीं द्रष्टव्यम्। प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः इति षष्ठी तत्पुरुषसमासः। प्रातिपदिकार्थश्च लिङ्गञ्च परिमाणञ्च वचनञ्च एतेषाम् इतरेतरयोगद्वन्द्वः प्रातिपदिकार्थलिङ्गपरिमाणवचनानि। प्रातिपदिकार्थलिङ्गपरिमाणवचनानि एव प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रम्। मयूरव्यंसकादेश्च इति समासप्रकरणे एकं सूत्रमस्ति। तेन सूत्रेण अत्र समासः वक्तव्यः, कर्मधारयसमासः। एवञ्च प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रं तस्मिन् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति सप्तमी। द्वन्द्वान्ते श्रूयमाणं पदं द्वन्द्वान्ते द्वन्द्वमध्ये द्वन्द्वादौ च श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति कश्चन न्यायः वर्तते। न्यायस्य अयमर्थः भवति द्वन्द्वसमासानन्तरं द्वन्द्वसमासस्य आदौ अथवा द्वन्द्वसमासस्य अन्ते अथवा द्वन्द्वसमासस्य मध्ये कश्चन शब्दः श्रूयते चेत् तत्र प्रत्येकं तस्य शब्दस्य अन्वयः कर्तव्यः इति न्यायार्थः। एवञ्च प्रातिपदिकार्थ इति सूत्रे द्वन्द्वसमासः कृतः। द्वन्द्वसमासानन्तरम् अन्ते मात्र इति पदं श्रूयते। अतः द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति न्यायेन मात्रशब्दस्य प्रत्येकं सम्बन्धः वक्तव्यः। एवञ्च प्रातिपदिकार्थमात्रे लिङ्गमात्राद्याधिक्ये परिमाणमात्रे संख्यामात्रे च प्रथमा स्यात् इति सूत्रार्थः फलति। तर्हि प्रातिपदिकार्थः कः इति इदानीं भवतां मनसि इदानीम् अयं प्रश्नः स्यात्, प्रातिपदिकार्थः इत्युक्ते कः इति। ग्रन्थकारः कथयति नियतोपस्थितिकः प्रातिपदिकार्थः इति।
तर्हि नियतोपस्थितिकः इत्यस्य नियतोपस्थितिकः प्रातिपदिकार्थः इत्यस्य कः अर्थः इति चेत् उच्यते यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः अर्थः प्रातिपदिकार्थः इति। नियतोपस्थितिकः प्रातिपदिकार्थः यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः प्रातिपदिकार्थः इति अवगमनात् प्राक् भवता अयम् अंशः विशेषतया अवगन्तव्यः वर्तते। तत्र द्विकं प्रातिपदिकार्थः, त्रिकं प्रातिपदिकार्थः, चतुष्कं प्रातिपदिकार्थः, पञ्चकं प्रातिपदिकार्थः इति शास्त्रे वादः वर्तते। एकं प्रातिपदिकार्थः इत्युक्ते जातिः, द्विकं प्रातिपदिकार्थः इत्युक्ते जातिः व्यक्तिश्च, त्रिकं प्रातिपदिकार्थः इत्युक्ते जातिः व्यक्तिः लिङ्गञ्च, चतुष्कं प्रातिपदिकार्थः इत्युक्ते जातिः व्यक्तिः लिङ्गं संख्या च, पञ्चकं प्रातिपदिकार्थः इत्युक्ते जातिः व्यक्तिः लिङ्गं संख्या कारकञ्च। प्रातिपदिकम् इत्युक्ते प्रकृतिः भवति। सुबुत्पत्तेः प्राक् यः भागः वर्तते तत् प्रातिपदिकम् इति व्यवह्रियते। एवञ्च तस्मात् प्रातिपदिकात् एव जातिव्यक्तिलिङ्गसंख्याकारकाणि भवन्ति। तदानीं प्रत्ययः प्रातिपदिके विद्यमानम् अर्थं द्योतयति। यथा उदाहरणार्थं रामः इति पदं, राम इति प्रातिपदिकं, तत्र जातिः वर्तते रामत्वरूपजातिः, व्यक्तिः वर्तते राम इति व्यक्तिः, लिङ्गं वर्तते पुंस्त्वं, संख्या वर्तते एकत्वरूपसंख्या, कारकं वर्तते कर्तृकारकम्। अतः जातिव्यक्तिलिङ्गसंख्याकारकाणि सर्वाण्यपि राम इति प्रातिपदिकेनैव बोध्यते। तर्हि राम इत्यत्र विद्यमान जातिव्यक्तिलिङ्गसंख्यादयः सु इति प्रत्ययेन द्योत्यते। यदि द्विकं प्रातिपदिकार्थः जातिः व्यक्तिः इति, तदानीं लिङ्गसंख्याकारकाणि प्रत्ययार्थाः भवन्ति। यदि त्रिकं प्रातिपदिकार्थः जातिः व्यक्ति लिङ्गमिति, तदानीं संख्याकारकञ्च प्रत्ययार्थः भवति। यदि चतुष्कं प्रातिपदिकार्थः जातिः व्यक्तिः लिङ्गं संख्या इति, तदानीं कारकं प्रत्ययार्थः। यदि पञ्चकं प्रातिपदिकार्थः तर्हि प्रत्ययः द्योतकः इति एवं शास्त्रे वादः वर्तते। सम्प्रति नियतोपस्थितिकः प्रातिपदिकार्थः इति उक्तम्। इत्युक्ते यस्मिन् प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति सः प्रातिपदिकार्थः। यथा देवतावाची रामशब्दः, राम इति प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति, देवतावाची रामशब्दस्य नियमेन उपस्थितिः भवति, अतः सः प्रातिपदिकार्थः। एवञ्च तादृशप्रातिपदिके अर्थे प्रथमा विभक्तिः भवति चेत् रामसु इति जाते शब्दाधिकारप्रक्रियायां रामः इति रूपम्। भवतां पुस्तके कृष्णः इति उदाहरणं दत्तं। यस्मिन् प्रातिपदिके उच्चारिते, कृष्ण इति प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति, देवतावाची कृष्णशब्दस्य अर्थस्य नियमेन उपस्थितिः भवति, अतः कृष्ण इति नियतोपस्थितिकः प्रातिपदिकार्थः। तादृशप्रातिपदिके अर्थे प्रथमा विभक्तिः भवति। अत्र भवता विशेषतया अवगन्तव्यः विषयः अयं वर्तते। कृष्ण इति शब्दस्य अनेके अर्थाः सन्ति। तत्र प्रधानतया
देवतावाची कृष्णशब्दः वर्तते, एवं वर्णवाची कृष्णशब्दः वर्तते। वर्णवाची कृष्णशब्दः यदा अत्र स्वीक्रियते तदा वर्णवाचककृष्णशब्दस्य बहुलिङ्गत्वात् सः वर्णवाची कृष्णशब्दः पुल्लिङ्गे वर्तते, स्त्रीलिङ्गे वर्तते, नपुंसकलिङ्गे च वर्तते। यथा कृष्णः पटः इति, कृष्णा शाटी इति, कृष्णं वस्त्रम् इति। वर्णवाची कृष्णशब्दस्य उच्चारणे कृष्ण इति प्रातिपदिके उच्चारिते यस्य अर्थस्य नियमेन उपस्थितिः भवति, अत्र नियमेन उपस्थितिः न भवति, नाम लिङ्गस्य आधिक्यं वर्तते। लिङ्गमपि अत्र प्रातिपदिके प्रतीयते इति कृत्वा नियतो प्रातिपदिकार्थ इत्यस्य उदाहरणं वर्णवाची कृष्णशब्दः न भवति, किन्तु देवतावाची कृष्णशब्दः पुल्लिङ्गे एव अस्ति इति कृत्वा तत् प्रातिपदिकार्थ इत्यस्य उदाहरणं भवति। अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणानि भवन्ति। अलिङ्गाः इत्युक्ते यस्य शब्दस्य लिङ्गमेव नास्ति ते अलिङ्गाः भवन्ति। एवं नियतलिङ्गाश्च एकस्मिन्नेव लिङ्गे कश्चित् शब्दः वर्तते चेत् सः नियतलिङ्गः भवति। अतः तदुभयं प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणं भवति। अनियतलिङ्गास्तु लिङ्गमात्राद्याधिक्ये इत्यस्य उदाहरणानि भवन्ति। तथा हि अलिङ्गाः उच्चैः नीचैः इति। अव्ययानां लिङ्गं नास्ति। नियतलिङ्गाश्च कृष्णः श्रीः ज्ञानम् इति। देवतावाची कृष्णशब्दः पुल्लिङ्गे एव वर्तते, एवं देवतावाची श्रीशब्दः स्त्रीलिङ्गे एव वर्तते, एवं ज्ञानशब्दः नपुंसकलिङ्गे एव वर्तते इति अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणानि भवन्ति। एवं च तु हि स्म इति अव्ययान्यपि, एवं रामः गोविन्दः लक्ष्मीः इति देवतावाची शब्दाः, इतोपि अन्ये शब्दाः प्रातिपदिकार्थ इत्यस्य उदाहरणानि भवन्ति। अनियतलिङ्गास्तु लिङ्गमात्राद्याधिक्यस्य उदाहरणानि भवन्ति। यथा तटः तटी तटम् इति। तटः तटी तटम् इति प्रातिपदिकार्थ इत्यस्य उदाहरणानि न भवन्ति। कुतः इति चेत् यस्मिन् प्रातिपदिके उच्चारिते तट इति प्रातिपदिके उच्चारिते यस्य अर्थस्य तटरूपस्य अर्थस्य नियमेन उपस्थितिः न भवति, नाम तटत्वेन रूपेण उपस्थितिः भवति चेदपि तत्र लिङ्गाधिक्यस्यापि उपस्थितिः भवति इति कृत्वा प्रातिपदिकार्थस्य उदाहरणम् एतन्न भवति। तटं त्रिषु इति अमरः। तटशब्दः त्रिषु लिङ्गेषु वर्तते, अतः लिङ्गम् अत्र अधिकतया भासते इति कृत्वा सूत्रे लिङ्गग्रहणं कृतम्। अतः लिङ्गमात्राद्याधिक्ये इदम् उदाहरणम्। तट इत्यत्र प्रातिपदिकार्थः वर्तते एव, प्रातिपदिकार्थेन सह इतोपि एकः अधिकः अर्थः अत्र लिङ्गविषयकः अस्ति इति कृत्वा प्रातिपदिकार्थ इत्यस्य उदाहरणम् एतन्न भवति। मधुरभाषा संस्कृतं मृदुलभाषा संस्कृतं मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम्।